ततः कपिं तं प्रसमीक्ष्य गर्वितं जितश्रमं शत्रुपराजयोर्जितम् अवैक्षदाक्षः समूर्तिनमानसः सपानपानि प्रगृहीतकार्मुक सहेमनिष्काङ्ग दशारुकुण्डलः समाससादासु पराक्रमः कपि दयोर्बभूव प्रतिमः समागमः सुरासुराणामभि सम्भ्रमप्रदः ररासभूमिर्तथा भवानुमान् ववौ न वायुः प्रचचाल चाचल कपे कुमारस्य च वीक्ष्य संयुगं ननाद चत्यौर् दधिश्च शुशुभे ततश्च वीरः सुमुगान् पदत्रिन सुवर्णपुङ्गान् सवीक्षान्निवोरगान् समाधिसंयोगविमोक्षदत्तव विचारणनद ह्रीङ्कविमूर्तयः पादयत् सदैशरैर्मूर्तिं सामं निबाधितैः चरन् सृक्दिग्धविवृतलोचन नवोदितादित्यनिभसरांशुमान् वयोरचादित्य इवांशुमालिकः